आज गुढीपाडवा असल्याने दुपारी 4:30 वाजता द्वारकामाई मंदिरामध्ये घंटानाद होईल। 5 वाजता बाबांच्या रथाची गावातून मिरवणूक निघेल। मिरवणूक परत आल्यानंतर धूप आरती सुरू होईल। रात्री 8:30 वाजता मंदिर स्टेजवर कीर्तनाचा कार्यक्रम होईल। आज गुड़ी पाड़वा होने के कारण द्वारकामाई मंदिर में 4:30 बजे घंटानाद होगा। शाम 5 बजे बाबा के रथ की शोभा यात्रा गांव से निकलेगी। रथ यात्रा वापस आने के बाद धूप आरती शुरू होगी। रात 8:30 बजे मंदिर स्टेज के ऊपर कीर्तन प्रोग्राम होगा। आता शिर्डी माझे पंढरपूर ही आरती सुरू होईल। आरतीनंतर दर्शनास प्रारंभ होईल। अब शिर्डी माझे पंढरपूर यह आरती होगी। आरती के बाद दर्शन कतार शुरू होगी। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। ओम सोमानकुस्मरणं कृणोहि ब्रह्मण सपदे अभिवन्दन औषिजाः अम्बे अम्बिकें बालिके नो मानयति कश्चनो सुसत्यशपकाः सुपदरिकां गाम्भीरवासिनीं ब्रह्मजनज्ञानं प्रथमं पुरस्ताद्विषीमदा सुरुचो वेद आवासबुद्ध्या उपमा अस्य पृष्ठाः सदश्च योरिव सदश्च विवाह रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमो रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरम्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। सद्गुरु साईनाथ गुरुवे नमः। प्रातः पूजनार्थे गन्धाक्षरपुष्पैः सम्भूवज्य अदद्धूपः वनस्पतिरसोद्भूतो गन्धाद्यो गन्धवुत्तमः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपं समर्पयामि साज्यं च वरति संयुक्तं वह्निना योजितं मयः दीपं गृहाण देवेश त्रैलोक्योतिमिरापः दीपं समर्पयामि धूपदीपान्तरेण उपहार नैवेद्यं निवेदयामि।